कर्मणे हरिः ओम हरिः ओम अग्नायाहि विदये गृह्णानो हव्यधादये इहोदा सत्सिवरीषि हरिः ओम हरिः ओम सन्नो देवीरभिष्टया वो भवन्तु विदये संयोरभिस्रवन्तु नः हरिः ओम हरिः ओम ओमित्यग्रे व्याहरेत् नम यदि पश्चात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरम् नम यदि अनवभ्रव सर्वमायुरेदि इन्द्रदे प्राजापत्यं राजपोषङ्गौ पत्यम् तदो मृतत्वमश्रुदे तदो मृतत्वमश्रुत इति एवं वेद इत्युपनिषद् धर्माण्यजराद्यानि गृह्यन्ते उदगेन पूर्वपक्षाः पुण्याघेषु कार्याणि यज्ञोपवेदिना प्रदक्षिणम् इच्छामोहि महाबाहुं रघुवीरं महाबलं गजेन मगदायान्तं रामं चत्रावृताननं सन्दृष्ट्वा शत्रुसन्तारं महर्षीणां सुगावकम् अभूप कृत्वा वैदेही भर्तारं परिजस्वजे सर्वलोकशरण्याय राघवाय महात्मने निवेदयतुमां क्षिप्रं विभीषणमुपस्थितं दासामाविरभूः सौरिस्मयमाणमुखाम्बुजः पीताम्बरधरस्रग्भिः साक्षात् मन्मथमन्मथः वैकुण्ठेदपरे लोके श्रिया सार्धं जगत्पतिः आस्ते विष्णुरचिन्त्यात्मा भक्तैः भागवतैः सह ज्योतिंसि विष्णुर्भुवनानि विष्णुर्वनानि विष्णुर्गिरयो दिशस्य नद्यः समुद्राः सैव सर्वं यदस्ति यन्नास्ति हि विप्रवर्या मायावे परमानन्दं ध्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करणे धीरे रमया सहमोददे वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति नमस्तस्मै वराहाय लीलयोद्धरते महीं पुरमद्य गतो यस्य मेरुक्कणगणायते फाल्गुणे मासि पूर्णायाम् उत्तरक्षेन्दु वासरे गोविन्दराजो भगवान् प्रादुरासीन्महामुने पद्मापद्मसरो मध्ये प्रसन्नवदने क्षण प्रादुरासीर्जगन्नाथं पश्यन्ति प्रियदर्शन भोगिराजगिरिं गत्वा स्वामि पुष्करणे दडे रमदे रमयैकान्ते रमणीये श्रियपतिः சென்னால் குடையாம் இருந்தால் சிங்காசனமாம் நின்னால் மரவடியாம் நீல்கடலுள் என்னும் புனையாம் அணிவிறக்காம் பூம்பட்டாம் புல்குமனையாம் திருமார்கரவு சென்னால் குடையாம் இருந்தால் சிங்காசனமாம் நின்னால் மரவடியாம் நீல்கடலுள் என்னும் புனையாம் அணிவிறக்காம் பூம்பட்டாம் புல்குமனையாம் திருமார்கரவு புனசங்கரதாங்க கல்பகத்வஜார விந்தாங்குஷ வஜ்ரலாஞ்சனம் त्रिविक्रमत्वच्छरणां भुजद्वयमदीयमूर्धानमलङ्करिष्यति ॐ अखिलभुवनजन्मस्तमभङ्गादलीले विनद विविधभूतव्रातरक्षैकदीक्षे श्रुतिशिरसि विदीप्ते ब्रह्मणि श्रीनिवासे भवतु मम परस्मिन् श्रीमुषी भक्तिरूपा परित्राणाय साधूनां विनाशाय चतुष्कृताम् धर्मसंस्थापनार्थाय सम्भवामि युगे युगे श्रीमाधवाङ्ग्रिजलजद्वय नित्यसेवा प्रेमाविलासय पराङ्गुसपादभक्तं कामादिदोषकरमात्मपदाश्रितानां रामानुजं यतिपतिं प्रणमाभिमूर्धना चरणमुपगदानां मानवानां सुराणाम् अभयवरदमेशं सच्चिदानन्दरूपं दिनकरसदकोटिप्रज्ञकोटिररत्नं द्विधिललितपदाब्जं भावये श्रीनिवासम् आदिदेव जगन्नाथ पुराण पुरुषोत्तम अनन्ददेव देवेशा नमस्ते गरुडध्वज श्रीनगर्यां मगापुर्यां ताम्रभर्णुत्तरे दडे तिन्त्रिणीमूलधाम्ने श्रीषटकोपायमङ्गलं विश्वाराधितवेङ्कटेशवरदः श्रीमन्दयावारिदे स्वामिन् अद्भुतचर्यवागममिदं पञ्चाङ्गमागर्ण्यतां सौमुख्यात् मम दीयसन्निधिभवम् यशृण्वतां देहिनाम् आरोग्यादिममोघसम्बधुभये
Gurvandi sarve graha Adyodaya sunuda mahartanda mandalodayadi Swasti Sri Chandramanena Sri Vikari nama sambatsaraha Dakshinayane Grishmaraduhu Ashadamasaha Angla sambatsaram rendu vela bandumidi Nedu Julai nala iravai rendavadedi Adi nala aravadedi సోమవారము పంచమే పదకొండు ఇరవై రెండు పూర్వభాద్ర నక్షత్రము ఐదు ముప్పై శోభనామయోగము పూజ్యం ఇరవై ఏడు తైదుళకరణము పదకొండు ఇరవై రెండు భోగ్యం నాలుగు నలభై రేపటి దినము జూలై నెల ఇరవై మూడవ తేదీ ఆడి నెల ఏడవ తేదీ మంగళవారము షష్ఠి పదహైదు యాభై ఉత్తరాభాద్ర నక్షత్రము పదకొండు ముప్పై రెండు అధిగండ నామయోగము ఒకటి నలభై ఎనిమిది వణిజీకరణము పదహైదు యాభై భోగ్యం నాలుగు ముప్పై పునఃశ్రవణము నేడు జూలై నెల ఇరవై రెండవ తేదీ ఆడి నెల ఆరవ తేదీ సోమవారము పంచమి పదకొండు ఇరవై రెండు పూర్వభాద్ర నక్షత్రము ఐదు ముప్పై శోభనామయోగము పూజ్యం ఇరవై ఏడు తైదులకరణము పదకొండు ఇరవై రెండు భోగ్యం నాలుగు నలభై కాళే వర్షదు పర్జన్య పృథివీ సస్యశాలిని దేశోయం క్షోపరహితో బ్రాహ్మణా సంతు నిర్భయా స్వస్తి ప్రజాభ్య పరిపాలయందాం న్యార్యేణ మార్గేణ మహిమహీసా గోబ్రాహ్మణేభ్య శుభమస్తు నిత్యం లోకా సమస్త సుఖినో భవంతు శ్రీవారి ఆదా Oh.